श्रीगुरुभ्यो नमः। हरिः ओम्। श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। आधिमाधीताय आधिमित्याधिम् आधीताय स्वाहा आधीतायेत्याधीताय स्वाहा स्वाहाधीतम् आधीतम् मनसे आधीतमित्याधीतम् मनसे स्वाहा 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 मनः मनः प्रजापतये प्रजापतये स्वाहा प्रजापतय इति प्रजापतये स्वाहा काय स्वाहा स्वाहा कस्मै कस्मै स्वाहा स्वाहा कथमस्मै कथमस्मै स्वाहा स्वाहादित्यै अदित्यै स्वाहा स्वाहादित्यै अदित्यै मह्यै मह्यै स्वाहा स्वाहादित्यै अदित्यै सुमृडीकायै सुमृडीकायै स्वाहा सुमृडीकाया इति सुमृडीकायै स्वाहा सरस्वत्यै सरस्वत्यै स्वाहा स्वाहा सरस्वत्यै सरस्वत्यै बृहत्यै बृहत्यै स्वाहा स्वाहा सरस्वत्यै सरस्वत्यै पावकायै पावकायै स्वाहा स्वाहा भूष्णे भूष्णे स्वाहा स्वाहा भूष्णे भूष्णे प्रपथ्याय प्रपथ्याय स्वाहा प्रपथ्यायेति प्रपथ्याय स्वाहा भूष्णे भूष्णे नरन्धिषाय नरन्धिषाय स्वाहा स्वाहा त्वष्ट्रे त्वष्ट्रे स्वाहा स्वाहा त्वष्ट्रे त्वष्ट्रे तुलीपाय तुलीपाय स्वाहा स्वाहा त्वष्ट्रे त्वष्ट्रे पुरुरूपाय पुरुरूपाय स्वाहा पुरुरूपायेति पुरुरूपाय स्वाहा विष्णवे विष्णवे स्वाहा स्वाहा विष्णवे विष्णवे निखुर्यपाय निखुर्यपाय स्वाहा निखुर्यपायेति निखुर्यपाय स्वाहा विष्णवे विष्णवे निभूयपाय निभूयपाय स्वाहा निभूयपायेति निभूयपाय स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा दद्भ्यः स्वाहा दद्भ्यैति दद्भ्यः स्वाहा हनोभ्याम् हनोभ्याग स्वाहा हनोभ्यामिति हनोभ्याम् स्वाहोष्ठाभ्याम् ओष्ठाभ्याग स्वाहा स्वाहा मुखाय मुखाय स्वाहा स्वाहा नासिकाभ्याम् नासिकाभ्याग स्वाहा स्वाहा अक्षीभ्याम् अक्षीभ्याग स्वाहा स्वाहा कर्णाभ्याम् कर्णाभ्याग स्वाहा
स्वाहा पारे पारयिक्षवः इक्षवो भार्येभ्यः अभार्येभ्यः पक्ष्मभ्यः पक्ष्मभ्यः स्वाहा पक्ष्मभ्यः पक्ष्मभ्यः स्वाहा पारे अपारयिक्षवः इक्षवो भार्येभ्यः पार्येभ्यः पक्ष्मभ्यः पक्ष्मभ्यः स्वाहा पक्ष्मभ्यः पक्ष्मभ्यः स्वाहा शीर्ष्णे शीर्ष्णे स्वाहा स्वाहा भ्रूभ्याग स्वाहा स्वाहा ललाटाय ललाटाय स्वाहा स्वाहा मूर्ध्ने मूर्ध्ने स्वाहा स्वाहा मस्तिष्काय मस्तिष्काय स्वाहा स्वाहा केशेभ्यः केशेभ्यः स्वाहा स्वाहा वहाय वहाय स्वाहा स्वाहा ग्रीवाभ्यः ग्रीवाभ्यः स्वाहा स्वाहा स्कन्धेभ्यः स्कन्धेभ्यः स्वाहा स्वाहा कीकसाभ्यः कीकसाभ्यः स्वाहा स्वाहा पृष्ठीभ्यः पृष्ठीभ्यः स्वाहा पृष्ठीभ्यः पृष्ठीभ्यः स्वाहा पादस्याय पादस्याय स्वाहा स्वाहा पार्श्वाभ्याम् पार्श्वाभ्याग स्वाहा स्वाहा गुंसाभ्याम् अगुंसाभ्याग स्वाहा स्वाहा दोषभ्याम् दोषभ्याग स्वाहा दोषभ्यामिति दोषाभ्याम् स्वाहा बाहुभ्याम् बाहुभ्याग स्वाहा बाहुभ्यामिति बाहुभ्याम् स्वाहा जङ्घाभ्याम् जङ्घाभ्याग स्वाहा स्वाहा श्रोणीभ्याम् श्रोणीभ्याग स्वाहा श्रोणीभ्यामिति श्रोणीभ्याम् स्वाहोरुभ्याम् ऊरुभ्याग स्वाहा ऊरुभ्यामित्यूरुभ्याम् स्वाहा अष्ठीवद्भ्याम् अष्ठीवद्भ्याग स्वाहा अष्ठीवद्भ्यामित्यष्ठीवदेभ्याम् स्वाहा जङ्घाभ्याम् जङ्घाभ्याग स्वाहा स्वाहा भसते भसते स्वाहा स्वाहा शिखण्डेभ्यः शिखण्डेभ्यः स्वाहा स्वाहा बालधानाय बालधानाय स्वाहा बालधानायेति बालधानाय स्वाहाण्डाभ्याम् आण्डाभ्याग स्वाहा स्वाहा शेपाय शेपाय स्वाहा स्वाहा रेतसे रेतसे स्वाहा स्वाहा प्रजाभ्यः प्रजाभ्यः स्वाहा प्रजाभ्यगिति प्रजाभ्यः स्वाहा प्रजननाय प्रजननाय स्वाहा प्रजननायेति प्रजननाय स्वाहा पद्भ्यः पद्भ्यः स्वाहा पद्भ्यैति पदेभ्यः स्वाहा शभेभ्यः शभेभ्यः स्वाहा स्वाहा लोमभ्यः लोमभ्यः स्वाहा लोमभ्यैति लोमभ्यः स्वाहा त्वचे त्वचे स्वाहा स्वाहा लोहिताय लोहिताय स्वाहा स्वाहा मागुंसाय मागुंसाय स्वाहा स्वाहा स्नावभ्यः स्नावभ्यः स्वाहा स्नावभ्यैति स्नावभ्यः स्वाहा अस्थभ्यः अस्थभ्यः स्वाहा अस्थभ्यैत्यस्थभ्यः स्वाहा मज्जभ्यः मज्जभ्यः स्वाहा मज्जभ्यैति मज्जभ्यः स्वाहाङ्गेभ्यः अङ्गेभ्यः स्वाहा स्वाहात्मने आत्मने स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा अञ्जेताय स्वाहा अञ्जेतायेत्यञ्जीयेताय स्वाहा अञ्जिसक्थाय अञ्जिसक्थाय स्वाहा अञ्जिसक्थायेत्यञ्जीसक्थाय स्वाहा श्रीपदे श्रीपदे स्वाहा श्रीपद इति श्रीपदे स्वाहा श्रीककुदे श्रीककुदे स्वाहा श्रीककुदे इति श्रीककुदे
स्वाहा शितिरन्ध्राय शितिरन्ध्राय स्वाहा शितिरन्ध्रायेति शितिरन्ध्राय स्वाहा शितिपृष्ठाय शितिपृष्ठाय स्वाहा शितिपृष्ठायेति शितिपृष्ठाय स्वाहा शित्यगुंसाय शित्यगुंसाय स्वाहा शित्यगुंसायेति शिति अगुंसाय स्वाहा पुष्पकर्णाय पुष्पकर्णाय स्वाहा पुष्पकर्णायेति पुष्पकर्णाय स्वाहा शित्योष्ठाय शित्योष्ठाय स्वाहा शित्योष्ठायेति शिति ओष्ठाय स्वाहा शितिभ्रवे शितिभ्रवे स्वाहा शितिभ्रव इति शितिभ्रवे स्वाहा शितिभजते शितिभजते स्वाहा शितिभजते इति शितिभजते स्वाहा श्वेतानुकाशाय श्वेतानुकाशाय स्वाहा श्वेतानुकाशायेति श्वेता अनुकाशाय स्वाहाञ्जये अञ्जये स्वाहा स्वाहा ललामाय ललामाय स्वाहा स्वाहा असितज्ञवे असितज्ञवे स्वाहा असितज्ञवैत्यसितज्ञवे स्वाहा कृष्णैताय कृष्णैताय स्वाहा कृष्णैतायेति कृष्णायेताय स्वाहा रोहिताय रोहितैताय स्वाहा रोहितैतायेति रोहितायेताय स्वाहा अरुणैताय अरुणैताय स्वाहा अरुणैतायेत्यरुणायेताय स्वाहेदृशाय ईदृशाय स्वाहा स्वाहा कीदृशाय कीदृशाय स्वाहा स्वाहा तादृशाय तादृशाय स्वाहा स्वाहा सदृशाय सदृशाय स्वाहा स्वाहा विसदृशाय विसदृशाय स्वाहा विसदृशायेति विसदृशाय स्वाहा सुसदृशाय सुसदृशाय स्वाहा सुसदृशायेति सुसदृशाय स्वाहा रूपाय रूपाय स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा कृष्णाय स्वाहा स्वाहा श्वेताय श्वेताय स्वाहा स्वाहा पिशङ्गाय पिशङ्गाय स्वाहा स्वाहा सारङ्गाय सारङ्गाय स्वाहा स्वाहा अरुणाय अरुणाय स्वाहा स्वाहा गौराय गौराय स्वाहा स्वाहा बभ्रवे बभ्रवे स्वाहा स्वाहा नकुलाय नकुलाय स्वाहा स्वाहा रोहिताय रोहिताय स्वाहा स्वाहा शोणाय शोणाय स्वाहा स्वाहा श्यामाय श्यामाय स्वाहा स्वाहा श्यामाय श्यामाय स्वाहा स्वाहा पाकलाय पाकलाय स्वाहा स्वाहा सुरूपाय सुरूपाय स्वाहा सुरूपायेति सुरूपाय स्वाहा अनुरूपाय अनुरूपाय स्वाहा अनुरूपायेत्यनुरूपाय स्वाहा विरूपाय विरूपाय स्वाहा विरूपायेति विरूपाय स्वाहा सरूपाय सरूपाय स्वाहा सरूपायेति सरूपाय स्वाहा प्रतिरूपाय प्रतिरूपाय स्वाहा प्रतिरूपायेति प्रतिरूपाय स्वाहा शबलाय शबलाय स्वाहा स्वाहा कमलाय कमलाय स्वाहा स्वाहा कृष्ण्यये कृष्ण्यये स्वाहा स्वाहा वृष्णिसख्याय वृष्णिसख्याय स्वाहा वृष्णिसख्यायेति वृष्णिसख्याय स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा ओषधीभ्यः स्वाहा ओषधीभ्य इत्योषधीभ्यः स्वाहा मूलेभ्यः मूलेभ्यः स्वाहा स्वाहा तूलेभ्यः तूलेभ्यः स्वाहा स्वाहा काण्डेभ्यः काण्डेभ्यः स्वाहा स्वाहा वलिषेभ्यः वलिषेभ्यः स्वाहा स्वाहा पुष्पेभ्यः पुष्पेभ्यः स्वाहा स्वाहा फलेभ्यः फलेभ्यः स्वाहा स्वाहा गृहीतेभ्यः गृहीतेभ्यः स्वाहा स्वाहा गृहीतेभ्यः अगृहीतेभ्यः स्वाहा स्वाहा
अपपन्नेभ्यः अपपन्नेभ्यः स्वाहा अपपन्नेभ्य इत्यवपन्नेभ्यः स्वाहा शयानेभ्यः शयानेभ्यः स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा वनस्पतिभ्यः स्वाहा वनस्पतिभ्यः वनस्पतिभ्यः स्वाहा मूलेभ्यः मूलेभ्यः स्वाहा स्वाहा तूलेभ्यः तूलेभ्यः स्वाहा स्वाहा स्कन्धोभ्यः स्कन्धोभ्यः स्वाहा स्कन्धोभ्य इति स्कन्धाभ्यः स्वाहा शाखाभ्यः शाखाभ्यः स्वाहा स्वाहा पर्णेभ्यः पर्णेभ्यः स्वाहा स्वाहा पुष्पेभ्यः पुष्पेभ्यः स्वाहा स्वाहा फलेभ्यः फलेभ्यः स्वाहा स्वाहा गृहीतेभ्यः गृहीतेभ्यः स्वाहा स्वाहा गृहीतेभ्यः अगृहीतेभ्यः स्वाहा स्वाहा अपपन्नेभ्यः अपपन्नेभ्यः स्वाहा अपपन्नेभ्य इत्यवपन्नेभ्यः स्वाहा शयानेभ्यः शयानेभ्यः स्वाहा स्वाहा शिष्टाय शिष्टाय स्वाहा स्वाहातिशिष्टाय अतिशिष्टाय स्वाहा अतिशिष्टायेत्यतिशिष्टाय स्वाहा परिशिष्टाय परिशिष्टाय स्वाहा परिशिष्टायेति परिशिष्टाय स्वाहा सगुंशिष्टाय सगुंशिष्टाय स्वाहा सगुंशिष्टायेति संशिष्टाय स्वाहोच्छिष्टाय उच्छिष्टाय स्वाहा उच्छिष्टायेत्युदशिष्टाय स्वाहा रिक्ताय रिक्ताय स्वाहा स्वाहा रिक्ताय अरिक्ताय स्वाहा स्वाहा प्ररिक्ताय प्ररिक्ताय स्वाहा प्ररिक्तायेति प्ररिक्ताय स्वाहा सगुंरिक्ताय सगुंरिक्ताय स्वाहा सगुंरिक्तायेति संरिक्ताय स्वाहोद्रिक्ताय उद्रिक्ताय स्वाहा उद्रिक्तायेत्युद्रिक्ताय स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा बृहस्पतिरकामयत अकामयत श्रत् श्रन्मे मे देवाः देवारधीरन् अधीरन् गच्छेयम् गच्छेयम् पुरोधा पुरोधामिति पुरोधामिति पुरहाधाम् इति सः स एतम् एतम् चतुर्विंशतिरात्रम् चतुर्विंशतिरात्रमपश्यत् चतुर्विंशतिरात्रमिति चतुर्विंशतिरात्रम् अपश्यत्तम् तमा आहरत् अहरत्तेन तेनायजत अयजत ततः ततो वै वै तस्मै श्रत् श्रद्देवाः देवा अदधत अदधतागच्छत् अगच्छत् पुरोधाम् पुरोधान्ये पुरोधामिति पुरहाधाम् य एवम् विद्वागुंसः विद्वागुंसश्चतुर्विंशतिरात्रम् चतुर्विंशतिरात्रमासते चतुर्विंशतिरात्रमिति चतुर्विंशतिरात्रम् आसते श्रत् श्रतेभ्यः येभ्यो मनुष्याः मनुष्या दधते दधते गच्छन्ति गच्छन्ति पुरोधाम् पुरोधाम् ज्योतिः पुरोधामिति पुरोधाम् ज्योतिर्गौः गौरायुः आयुरिति इति त्रिहाः भवन्ति ग्रहा इति त्रिआः भवन्ति इयम् वावज्योतिः ज्योतिरन्तरिक्षम् अन्तरिक्षम् गौः गौरसो असा वायुः आयुरिमानेव एव लोकानभ्यारोहन्ति अभ्यारोहन्तीत्यभि आरोहन्ति अभिपूर्वम् त्रिहाः अभिपूर्वमित्यभिपूर्वम् त्रिहा भवन्ति त्रिहा इति त्रिआः भवन्त्यभिपूर्वम् अभिपूर्वमेव अभिपूर्वमित्यभिपूर्वम् एव सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमभ्यारोहन्ति अभ्यारो
आरोहन्ति सत्रम् अभ्यारोहन्तीत्यभि आरोहन्ति असत्रम् वै वा एतद्यत् यदछन्दोमम् अछन्दोमं यत् अछन्दोममित्यछन्दः मम् यच्छन्दोमाः छन्दोमा भवन्ति छन्दोमा इति छन्दः माः भवन्ति तेन सत्रम् देवताः देवता एव पृष्ठैरव अवरुन्धते रुन्धते पशून् छन्दोमैः छन्दोमैरोजः छन्दोमैरिति छन्दः मैः ओजो वै वीर्यम् पृष्ठानि पशवश्छन्दोमाः छन्दोमा ओजसि छन्दोमा इति छन्दः माः ओजस्येव वीर्ये पशुषु प्रतिष्ठन्ति बृहद्रथन्दराभ्याम् यन्ति बृहद्रथन्दराभ्यामिति बृहद्रथन्दराभ्याम् यन्ति इयम् वावरथन्दरम् रथन्दरमिति रथन्दरम् असौ बृहदाभ्यामेव देवयन्ति यन्त्यथो अथो अनयोः अथो इत्यथो अनयोरेव प्रतिष्ठन्ति एते वै यज्ञस्याञ्जसायनी श्रुति अञ्जसायनी इत्यञ्जसा अयनी श्रुति श्रुति इति श्रुति ताभ्यामेव एव सुवर्गम् लोकमिति सुभागम् लोकम् यन्ति चतुर्विंशतिरात्रो भवति चतुर्विंशतिरात्र इति चतुर्विंशतिरात्रः भवति चतुर्विंशतिरर्धमासाः चतुर्विंशतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धमासाः संवत्सर इति संवत्सरः सुवर्गः संवत्सर इति संवत्सरः सुवर्गो लोकः सुवर्ग इति सुभागः लोकः संवत्सरे संवत्सर इति संवत्सरे एव सुवर्गे लोके सुवर्ग इति सुभागे लोके प्रतिष्ठन्ति अथो चतुर्विंशत्यक्षरा अथो इत्यथो चतुर्विंशत्यक्षरा गायत्री चतुर्विंशत्यक्षरे चतुर्विंशति अक्षरा गायत्री ब्रह्मवर्चसम् गायत्र्या ब्रह्मवर्चसमिति ब्रह्मवर्चसम् गायत्र्यैव एव ब्रह्मवर्चसे ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवरुन्धते अधिरात्रावभितः इत्यधिरात्रौ अभितो भवतो ब्रह्मवर्चसस्य परिगृहीत्यै ब्रह्मवर्चसस्येति ब्रह्मवर्चसस्य परिगृहीत्यादिति परिगृहीत्यै यथा वै मनुष्या एवं देवा अग्रासन् आसन्ते ते अकामयन्तावर्तिम् पाप्मानम् मृत्युमपहत्य दैवीम् अपहत्येत्यपहत्य दैवीकुम् सकुंसदम् गच्छेम सकुंसदमिति संसदम् गच्छेमेति इति ते एतम् चतुर्विंशतिरात्रमपश्यन् चतुर्विंशतिरात्रमिति चतुर्विंशतिरात्रम् अपश्यन्तम् तमा आहरन् तेनायजन्त ततः ततो वै ते अवर्तिम् पाप्मानम् मृत्युमपहत्य दैवीम् अपहत्येत्यपहत्य दैवीकुम् सकुंसदमगच्छन् सकुंसदमिति संसदम् अगच्छन् ये एवम्
एवं विद्वागुंसः चतुर्विंशतिरात्रम् चतुर्विंशतिरात्रमासते चतुर्विंशतिरात्रमिति चतुर्विंशतिरात्र आसते अवर्तिमेव एव पाप्मानमपहत्य श्रियम् अपहत्येत्यपहत्य श्रियम् गच्छन्ति श्रीः हि मनुष्यस्य दैवी सकुंसज्योतिः सकुंसदिति संसद ज्योतिरतिरात्रः अतिरात्रो भवति अतिरात्र इत्यतिरात्रः भवति सुवर्गस्य लोकस्य लोकस्य अनुख्यात्यै पृष्ठ्यः अनुख्यात्यायित्यनुख्यात्यै पृष्ठ्यः षडहो भवति षडः इति भवति षड्वै वा ऋतवः संवत्सर इति संवत्सरः मासाः अर्धमासा ऋतवः अर्धमासा इत्यर्धमासाः ऋतवः प्रविश्य प्रविश्येति प्राविश्य दैवीगुं सकुंसदमगच्छन् सकुंसदमिति संसदम् अगच्छन् ये एवं विद्वागुंसश्चतुर्विंशतिरात्रम् चतुर्विंशतिरात्रमासते चतुर्विंशतिरात्रमिति चतुर्विंशतिरात्रम् आसते संवत्सरमिति संवत्सरम् एव प्रविश्य प्रविश्येति प्राविश्य पश्यसीकुं सकुंसदम् गच्छन्ति सकुंसदमिति संसदम् गच्छन्ति त्रयस्त्रिगुंशा अवस्थाते त्रयस्त्रिगुंशा इति त्रिगुंशाः अवस्थात् भवन्ति त्रयस्त्रिगुंशाः परस्तात् त्रयस्त्रिगुंशा इति त्रिगुंशाः परस्तात् त्रयस्त्रिगुंशैरेव त्रयस्त्रिगुंशैरिति त्रिगुंशैः एवो भजतः उभजयो अवर्तिम् पाप्मानमपहत्य दैवीम् अपहत्येत्यपहत्य दैवीगुं सकुंसदम् मध्यतः सकुंसदमिति संसदम् मध्यतो गच्छन्ति पृष्ठानि हि दैवी सकुंसदिति संसद जामि वै वा एतत् कुर्वन्ति त्रयस्त्रिगुंशाः अन्वञ्चः त्रयस्त्रिगुंशा इति त्रिगुंशाः अन्वञ्चो मध्ये अनिरुक्तो भवति अनिरुक्त इत्यनिः उक्तः भवति तेन अजाम्योर्ध्वानि पृष्ठानि भवन्त्यूर्ध्वाश्छन्दोमाः छन्दोमा उभाभ्याः छन्दोमा इति छन्दः माः उभाभ्यागं रूपाभ्यागं सुवर्गं लोकमिति सुभागं लोकयन्ति असत्रमं वै वा एतद्यत् अछन्दोमं अछन्दोममित्यछन्दः यच्छन्दोमाः छन्दोमा भवन्ति छन्दोमा इति छन्दः माः भवन्ति तेन सत्रं देवता एव पृष्ठैरव अवरुन्धते पशून् छन्दोमैरोजः छन्दोमैरिति छन्दः मैः ओजो वै वीर्यं पृष्ठानि पशवश्छन्दोमाः छन्दोमा ओजसि छन्दोमा इति छन्दः माः ओजस्येव वीर्ये
वीर्ये पशुषु पशुषु प्रतिष्ठन्ति तिष्ठन्ति त्रयः त्रयस्त्रिगुंशाः त्रयस्त्रिगुंशा अवस्थात् त्रयस्त्रिगुंशा इति त्रयः त्रिगुंशाः अवस्थात् भवन्ति त्रयः त्रयस्त्रिगुंशाः त्रयस्त्रिगुंशा परस्तात् त्रयस्त्रिगुंशा इति त्रयः त्रिगुंशाः परस्तान्मध्ये पृष्ठान्युरः पुरो वै त्रयस्त्रिगुंशाः त्रयस्त्रिगुंशा आत्मा त्रयस्त्रिगुंशा इति त्रयः त्रिगुंशाः आत्मा पृष्ठान्यात्मने आत्मन एव तद्यजमानाः शर्म नश्यन्ते अनार्त्यै बृहद्रथन्दराभ्याः यन्ति बृहद्रथन्दराभ्यामिति बृहद्रथन्दराभ्याः यन्तीयम् इयम् वावरथन्दरम् रथन्दरमसौ रथन्दरमिति रथन्दरम् असौ बृहदाभ्यामेव यन्ति यन्त्यथो अथो अनयोः अथो इत्यथो अनयोरेव प्रतिष्ठन्ति एते वै यज्ञस्याञ्जसायनी श्रुति अञ्जसायनी इत्यञ्जसायनी श्रुतिताभ्याः श्रुति इति श्रुति ताभ्यामेव सुवर्गम् सुवर्गमिति सुवहागम् लोकं यन्ति पराञ्चो वै वा एते सुवर्गम् सुवर्गमिति सुवहागम् लोकमभ्यारोहन्ति ये अभ्यारोहन्तीत्यभि आरोहन्ति ये पराचीनानि पृष्ठान्युपयन्ति उपयन्तीत्युपयन्ति षडहो भवति षडः इति षडः भवति प्रत्यवरोढ्या इति प्रति अवरोढ्यै अथो प्रतिष्ठित्यै अथो इत्यथो प्रतिष्ठित्या उभयोः प्रतिष्ठित्या इति प्रतिष्ठित्यै ऋद्भोत् उत्तिष्ठन्ति त्रिवृत इति त्रिवृतः त्रिवृतमिति त्रिवृतम् उपयन्ति यन्ति स्तोमानागुं सम्पत्यै प्रभवाय सम्पत्या इति सम्पत्यै प्रभवाय ज्योतिः प्रभवायेति प्रभवाय ज्योतिरग्निष्टोमः अग्निष्टोमो भवति अग्निष्टोम इत्यग्निस्तोमः भवत्ययम् अयम् वावसः सक्षयः क्षयोऽस्मात् अस्मादेव तेन क्षयात् क्षयान् नयन्ति चतुर्विंशतिरात्रो भवति चतुर्विंशतिरात्र इति चतुर्विंशतिरात्रः भवति चतुर्विंशतिरर्धमासाः चतुर्विंशतिरिति चतुर्विंशतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धमासाः
संवत्सरः संवत्सरः संवत्सर इति संवत्सरः संवत्सरः सुवर्गः संवत्सर इति संवत्सरः सुवर्गो लोकः सुवर्ग इति सुभागः लोकः संवत्सरे संवत्सर एव संवत्सर इति संवत्सरे एव सुवर्गे सुवर्गे लोके सुवर्ग इति सुभागे लोके प्रतिष्ठन्ति तिष्ठन्त्यथो अथो चतुर्विंशत्यक्षरा अथो इत्यथो चतुर्विंशत्यक्षरा गायत्री चतुर्विंशत्यक्षरेति चतुर्विंशति अक्षरा गायत्री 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 ब्रह्मवर्चसं ब्रह्मवर्चसं गायत्र्या ब्रह्मवर्चसमिति ब्रह्मवर्चसं गायत्र्यैव एव ब्रह्मवर्चसं ब्रह्मवर्चसमव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवरुन्धते रुन्धते रात्रौ अधिरात्रावभितः अधिरात्रावित्यधि रात्रौ अभितो भवतः भवतो ब्रह्मवर्चसस्य ब्रह्मवर्चसस्य परिगृहीत्यै ब्रह्मवर्चसस्येति ब्रह्मवर्चसस्य परिगृहीत्या इति परिगृहीत्यै ब्राह्मणो ब्रह्मवर्चसी यथामास्मिन् राष्ट्रे राजन्यैषभ्यः शूरो महारथो जायताम् दोग्धीधेनुर्वोढानड्वानाशुः सप्तिः पुरन्धिर्योषा जिष्णोरथेष्ठाः सभेजो युवास्य यजमानस्य वीरो निकामेन पर्जन्यो वर्षतु फलिन्यो न ओषधयः पर्यन्तां योगक्षेमो नः कल्पताम् छद्वगुं संवदध्वं संभो मनागुंसि जानताम् देवाभागं यथा पूर्वे संजानाना उपासत समानो मन्त्रः समितिः समानी समानं मनः सह चित्तमेषाम् समानं केतो अभिषगुं रभध्वम् संज्ञानेन वो हविषा यजामः समानी आकूतिः समाना हृदयानि वः समानमस्तु वो मनः यथा भस्सु सहसति संज्ञानं नश्वैः संज्ञानमरणैः संज्ञानमश्विना युवम् इहास्मासु नियच्छतम् संज्ञानं मे बृहस्पतिः संज्ञानगुं सविता करत् संज्ञानमश्विना युवम् इह मह्यं नियच्छतम् उपच्छायामि वघ्रे अस्त्वनिराकरणं धारयिता भूया संकर्णयोः श्रुतं माच्यो ध्वन्ममामुष्य ॐ सत्यं तपः श्रुतं तपः शान्तं तपोदमस्तपः शमस्तपोदानं तपो यज्ञं तपो भूर्भुवः सुवर्ब्रह्मैतदुपास्यैतत्तपः मद्भुतं प्रियमिन्द्रस्य काम्यम् स निर्मेधामयाशिषम्
कान्ताय कल्याण निधये निधयेऽर्चिना